कथं वाचालोऽपि प्रकटमणिमञ्जीरनि नदैः कथं वाचालोऽपि प्रकटमणिमञ्जीरनि नदैः सदैवानन्दार्द्रान् विरचयति वाचं यमजनान् सदैवानन्दार्द्रान् विरचयति वाचं यमजनान् प्रकृत्या ते सोणः छविरपि च कामाक्षि चरणो प्रकृत्या ते शोणः छविरपि च कामाक्षि चरणो मनीषा नैर्मल्यं कथमिवन ऋणां मां सलयते मनीषा नैर्मल्यं कथमिवन ऋणां मां सलयते चलतृष्णावीचि परिचलनपर्याकुलतया चलतृष्णावीची परिचलन पर्याकुलतया मुहुर्भ्रान्त्या तान्तः परम शिव वामाक्षि परवान् मुहुर्भ्रान्त्या तां तः परम शिव वामाक्षि परवान् तिथिषुः कामाक्षि प्रचुरतर कर्मा कामाक्षि प्रचुरतरकर्माम्बुधिममुं कदाहं लप्स्येते चरणमणिसेतुं गिरिसुते कदाहं लप्स्येते चरणमणिषेतुङ्गिरिसुते विशिष्यं तां प्रज्ञा सरिति दुरितग्रीष्मसमया विशिष्यं तां प्रज्ञा सरिति दुरितग्रीष्मसमया प्रभावेण क्षीणे सति मम मनः केकि के निषुचा प्रभावेण क्षीणे सति मम मनः केकि के निशुचा त्वदीयः कामाक्षि स्फुरितचरणां बोधमहिमा त्वदीयः कामाक्षि स्फुरितचरणां बोधमहिमा नभो मासाटोपं नगपतिपते किं न कुरुते नभो मासाटोपं नगपतिसुते किं न कुरुते विनम्राणां चेतो भवनवल्भे चरणा विनम्राणां चेतो भवनवल्भे चरणा प्रदीपे प्राकाश्यं दधति तव निर्धूत तमसी प्रदीपे प्राकाश्यं दधति तव निर्धूत असीमा असि मा कामाक्षि स्वयमलघु दुष्कर्मलहरि असि मा कामाक्षी स्वयमलघु दुष्कर्मलहरि विघूर्ज विघूर्णन्ति शान्तिम् शलभपरिपाटीव भजते विघूर्णन्ति शान्तिं शलभपरिपाटीव भजते विराजन्ति सुक्तिर्नख किरणमुक्ता विराजन्ति सुक्तिर्नख मणितते विपत्पाथोरासौ तरिरपि नराणां प्रणमताम् विपत्पाथो रासौ तरिरपि नराणां प्रणमतां त्वदीयः कामाक्षि ध्रुवमलघुवमिर्भववने त्वदीयः ध्रुवमलघुवमिर्भववने मुनीनाज्ञानाग्ने अरणिरयमङ्घ्रिर्विजयते ज्ञानाग्नेररणिरयमङ्घ्रिर्विजयते समस्तैः संसेव्यः सततमपि कामाक्षि विबुधैः समस्तै संसेव्यः सततमपि कामाक्षि विबुधैः स्तुतो गन्धर्वस्त्री सुललितविपञ्चीकळरवैः स्तुतो गन्धर्वस्त्री सुललितविपञ्ची कळरवैः भवत्या छिन्धानो भवगिरिकुलं जृम्भितमो भवत्या छिन्धानो भवगिरिकुलं जृम्भितमो मातः चरणपुरुहूतो विजयते बलद्रोही मातः चरण विजयते वसन्तं भक्तानामपि मनसि नित्यं परिलसत् वसन्तं भक्तानामपि मनसि नित्यं परिलसत् घनच्छाया पूर्णम् शुचिमपि नृणां तापश्य मनम् शुचिमपि नृणां तापशमनं न केन्द्योस् शिशिरमपि पद्मोदयकरं न केन्द्युद्योत्स्नाभिः शिशिरमपि पद्मोदयकरं नमामः कामाक्ष्याः चरणमधिकाश्चर्यकरणम् नमामः कामाक्ष्याः चरणमधिकाश्चर्यकरणम् कवीन्द्राणां नाना भणिति गुणचित्रीकृतवचः कवीन्द्राणां नाना भणिति गुणचित्रीकृतवचः प्रपञ्चव्यापार प्रकटनकला कौशलनिधिः प्रपञ्चव्यापार प्रकटनकला कला कौशलनिधिः अधः कुर्वन्नब्जम् सनक भृगु मुख्यैर्मुनिजनैः अधः कुर्वन्नब्जम् सनक नमस्य कामाक्षा चरणपरमेष्ठी विजयते नमस्य कामाक्षा रणपरमेष्ठी विजयते भवत्याः कामाक्षि स्फुरितपदपङ्केरुहभुवां भवत्याः कामाक्षि स्फुरितपदपङ्केरुहभुवां परागाणां वूरैः परिहृतकळङ्कव्यतिकरैः प परागाणां वूरैः परिहृत कलङ्कव्यतिकरैः नता नामामृष्टे हृदयमुकुरे निर्मलरुचि नता नामा हृदयमुकुरे निर्मलरुचि प्रसन्न निःशेषम् प्रतिफलति विश्वं गिरिसुते प्रसन्न निशेषम् प्रतिफलति विश्वं गिरिसुते तव त्रस्तं पादात् किसलयमरण्यां तरमगात् तव त्रस्तं पादात् किसलयमरण्यां तरमगात् परं रेखारूपं कमलममुमेवाश्रितमभूत् परं रेखारूपं कमलममुमेवाश्रितमभूत् जितानां कामाक्षी द्वितयमपि युक्तं परिभवे जितानां कामाक्षि द्वितयमपि युक्तं परिभवे विदेशे वासोवा वा चरणगमनं वासो वा निजरिपोः विदे वा चरणगमनं वा निजरिपोः गृहीत्वा याद्यम् देसिककृपा गृहीत्वा यथार्थ्यं निगमवचसां देसिककृपा कटाक्षार्कद्योतिस्समित ममता बन्धतमसः कटाक्षार्कद्योतिस्समित ममता बन्धतमसः यतं ते प्रतिदिवसमन्तर्दृढयितुं यतं ते प्रतिदिवसमन्तर्दृढयितुं त्वदीयं पा पादाब्जं सुकृतपरिपाकेन सुजनाः त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः जडानामप्यम्बस्मरणसमये त्वच्चरणयोः जडानामप्यम्बस्मरणसमये त्वच्चरणयोः भ्रमन्मन्धक्ष्मा भृत घुमघुमित सिन्धुप्रतिभटाः भ्रमन्मन्थक्ष्माभृत् घुमघुमितसिन्धुप्रतिभटाः प्रसन्नाः कामाक्षि प्रसभमधरस्पन्दनकला प्रसन्नाः कामाक्षि प्रसभमधरस्पन्दनकला विभान्ति स्वच्छन्दम् प्रकृतिपरिपक्वा भणितयः विभान्ति स्वच्छन्दं प्रकृतिपरिपक्वा भणितयः वहन्नप्यश्रान्तं मधुरनिनदं हंसकमसौ वहन्नप्यश्रान्तं मधुरनिनदं हंसकमसौ तमेवाधः कर्तुं किमिव यतते केळिगमने तमेवाधः कर्तुं किमिव यतते केळिगमने भवस्यैवानन्दं विदधदपि कामाक्षिचरणो भवस्यैवानन्दं विदधदपि कामाक्षिचरणो भवत्यास्तद्रोहं भगवति किमेवं वितनुते भवत्यास्तद्रोहं भगवति किमेवं वितनुते यदत्यन्तं तां यत्यलस गतिवार्ता स्वपि शिवे यदत्यन्तं तां यत्यलस गतिवार्ता स्वपि शिवे तदेतत् कामाक्षि प्रकृतिमृदुलं ते पदयुगं तदेतत् कामाक्षि प्रकृतमृदुलं ते पदयुगं किरीटै सङ्घट्टं कथमिव सुरौघस्य सहते किरीटैकसङ्घट्टम् कथमिव सुरौघ से सहते मुनींद्राणमास्ते मन कथम सूचिनी सीते मुनींद्राणस्ते मनसी चूचिश मनोरङ्गे मत्के विबुधजन सम्मोदजननी मनोरङ्गे मत्के विबुधजन सम्मोदजननी परागव्यासं गा सरसमृदु संचार सुभग परागव्यासं गा सरसमृदुसञ्चारसुभगा मनोज्ञा कामाक्षी प्रकटयतुलास्य प्रकरणं मनोज्ञा कामाक्षी प्रकटयतुलास्य प्रकरणं रणन्मञ्जीराते चरणयुगली नर्तनवधूः रणन्मञ्जीराते चरणयुगली नर्तनवधूः परिष्कुर्वन् पशुपतिकपर्दं च विषये परिष्कुर्वन् मातः पशुपतिकपर्दं च विषये पराचां हृत्पद्मं परमभणिति नां च मकुटं पराचां हृत्पद्मं परमभणिति च मकुटं परस्ते पादोऽयं परिहरतु कामाक्षि ममता परस्ते पादोऽयं परिहरतु कामाक्षि ममता पराधीनत्वं मे परिमुषितपाथोजमहिमा पराधीनत्वं मे परिमुषितपाथोजमहिमा प्रसूनैः सम्पर्का दमर कुन्तलभवैः प्रसूनैः सम्पर्का दमर तरुणे समपि कामाक्षि नमतां दानादनि समपि कामाक्षि नमतां स्वसङ्गात्कं केळि प्रसवजनकत्वेन च तव त्रिधा धत्ते वार्तां सुरभिरितिपादो गिरिसुते त्रिधा धत्ते वार्तां सुरभिरितिपादो गिरिसुते महामोहस्तेन यतिकरि पालयति यो महामोहस्तेन व्यतिकरभयात् पालयति यो विनिक्षिप्तं स्वस्मिन् मुनिजनमनोरत्नमनिसं विनिक्षिप्तं स्वस्मिन् मुनिजनमनोरत्नमनिसं सरागस्योद्रेकात् सततमपि कामाक्षितरसा सरागस्योद्रेकात् सततमपि कामाक्षितरसा तरसा किमेवं पादोऽसौ किसलयरुचिं रोचयति ते किमेवं सं किमेवं पादोऽसौ सलयरुचिं रोचयति ते सदा स्वादुंकारं विषयलहरी सालिकणिकां सदा कारं विषयलहरी सालिकणिकां समास्वाद्यश्रान्तं हृदयसुखपोतिं जननि मे समास्वाद्यश्रान्तं हृदयसुखपोतिं जननि मे कृपाजाले फाले क्षणमहिषिकामाक्षिर भसा कृपा जाले फाले क्षणमहिषि कामाक्षीरभसा द्रुहि त्वारुन्दिधाश्चरणयुगली पञ्जरपुटे त्वारुन्दिथाश्चरणयुगली पञ्जरपुटे धुनानं कामाक्षी स्मरणलवमात्रेण जडिमा धुनानं कामाक्षि स्मरणलवमात्रेण लवमात्रेण जडिमा ज्वर प्रौढ़िंगूढ़स्थि निगमनकुंजकुहरे ज्वर प्रौढ़ि गूढ़स्थि निगमनकुंजकुहरे अलभ्यं सर्व कतिचन लभं तेतिन अलभ्यं सर्व कतिचन लभं तेतिन चिरादन स्तव चरण सिद्धौषम चिरादनिष्तव चरण सिद्धौषधमिदम् रणन्मं जीराभ्याम् ललितगमनाभ्यां सुकृतिनां रणीराभ्यां ललितगमनाभ्यां सुकृतिनां मनोवास्तव्याभ्यां मथिततिमिराभ्यां न खरु च मनोवास्तव्याभ्यां मदिततिमिराभ्यां न च निधेयाभ्यां पत्या निजशिरसि कामाक्षि सततं निधेयाभ्यां पत्या निजशिरसि कामाक्षे

शमधनजनानां परिषदां चिराल्लभ्ये भक्त्या शमधनजनानां परिषदां मनो मत्कः पदकमलयुग्मे जननिते मनोभृङ्गो मनो मत्कः पदकमलयुग्मे जननिते प्रकामं कामाक्षी त्रिपुर रमतां प्रकामं कामाक्षी त्रिपुरहर रमतां शिवे संवित् पासै शशि सकलचोडप्रियतमे स निर्गत्या गत्या, गत्या गिरिसुते शिवे संवित्पासै सशि सकलचूडप्रियतमे स निर्गत्यागत्याजित सुरवरे भे गिरिसुते यतं ते सन्तस्ते चरणनळिनालानयुगले यतं सन्तस्ते चरणनलिनालानयुगले सदा बद्धुं चित्ता प्रमदकरियोधं दृढतरं सदा बद्धुं चित्तः प्रमदकरियोधं दृढतरम् यशः सुते मातर्मधुरकवितां पक्ष्मलयते यशः सूते मातर्मधुरकवितां पक्ष्मळयते श्रियं धत्ते चित्ते कमपि परिपाकं प्रथयते श्रियं धत्ते चित्ते कमपि परिपाकं प्रथयते सतां पाशग्रन्थिं शिथिलयति किं किं न कुरुते सतां पाशग्रन्थिं शिथिलयति किं किं न कुरुते प्रपन्ने कामाक्षा चरणयो प्रपन्ने कामाक्षा चरणयो मनीषां माहेन्द्रिं ककुभमिवते कामपि दशां मनीषां माहेन्द्रिं ककुभमिव ते कामपि दशा प्रधत्ते कामाक्ष्याश्चरणतरुणादित्यकिरणः प्रधत्ते कामाक्ष्याश्चरणतरुणादित्यकिरणः यदीये सम्पर्के धृतरसमरं दाकवयताम् यदीये सम्पर्के धृतरसमरं दाकवयताम् परीपाकं धत्ते परिमलवती सूक्तिनळिनी परिपाकं धत्ते परिमलवती सूक्तिनळिनी पुरा मारा रातिः पुरमजयदम्बस्तवशतैः पुरा, पुरा मारारातिः पुरमजयदम्ब स्तवसतैः प्रसन्नायां सत्यां त्वयितु हि न शैलेन्द्रतनये प्रसन्नायां सत्यां त्वयितु हि न शैलेन्द्रतनये अतस्ते कामाक्षि स्फुरतु तरसा कालसमये अतस्ते कामाक्षि स्फुरतु तरसा कालसमये समायाते मातर मम मनसि पादाब्जयुगळम् समायाते मात मम मनसि पादाब्जयुगळम् पदद्वन्द्वं मन्दं गतिषु निवसन्तं हृदि सतां पदद्वन्द्वं मन्दं गतिषु निवसन्तं हृदि सतां गिरामन्ते भ्रान्तं कृतकरहितानां परिवृढे गिरामन्ते भ्रान्तं कृतकरहितानां परिवृढे जनानामानन्दं जननिजनयन्तं प्रणमतां जनानामानन्दं जननिजनयन्तं प्रणमतां त्वदीयं कामाक्षी प्रतिदिनमहं नौमि विमलं त्वदीयं कामाक्षी प्रतिदिनमहं नौमि विमलम् इदं यः कामाक्ष्याश्चरणनलिनस्तोत्रशतकम् इदं यः कामाक्ष्याश्चरणनलिनस्तोत्रशतकं जपेन् नित्यं भक्त्या निखिलजगदाह्लादजनकम् जपेन् नित्यं भक्त्या निखिलजगदाह्लादजनकम् सविश्वेषां वन्द्य सकलकविलोकैकतिलकः का सवि स्वेषां वन्द्यः सकलकविलोकैकतिलकश्चिरं का भुक्त्वा भोगान् परिणमति चिद्रोपकलया